ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्तिमं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 18-तमः पाठः गतपाठः प्रवृत्तः। अधुना तावत् तस्मिन् 18-तमे पाठे अस्माभिः किं पठितं तदेकवारं स्मरामः। तत्र स्यन्दुधातु नैव तत्र एतद् आदौ तावत् ध्वंसु भ्रंसु अवस्रंसने अर्थे धातुद्वयं पठितं, तस्य रूपाणि अस्माभिः तत्र उक्तानि। तत्र ध्वंसते ध्वंसेते ध्वंसन्ते इत्यादीनि रूपाणि, भ्रंससे भ्रंसेते, भ्रंसु इति भ्रंशु इति एवं रीत्यापि कैश्चित् पठ्यते इति तत्र ज्ञातं। ततश्च स्रन्भु विश्वासे इति धातुः पठितः। तदनन्तरं वृतुवर्तने इति च धातुः पठितः। वृतुवर्तने इत्यतः आरभ्य अग्रे ये पञ्चधातवः आहत्य भवन्ति, नाम पञ्चमः अयं, चत्वारः इतोपि अग्रे। तत्र कश्चन विशेषः पठितः, वृद्भ्यस्य सनोः इति। तत्र उक्तं वृतादिभ्यः परस्मैपदं वा स्यात् स्ये सनि च इति। अपि च न वृद्भ्यश्चतुर्भ्यः अस्य धातोः विषये उक्तम्, एतेन सूत्रेण उक्तम्। एभ्यः सकारादेः आर्धधातुकस्य इट् न स्यात्, इडागमः न भवति तङानयोः अभावे इति। तत्र वर्त्स्यति वर्तिष्यते, अवृतत् अवर्तिष्ठ, अवर्त्स्यत् अवर्तिष्यत इति इमानि रूपाणि दृष्टानि। तदनन्तरं तत्र वृधु वृद्धौ इति शुधु शब्दकुत्साय इत्यनयोः वृतुधातुवदेव रूपाणि अस्माभिः उक्तानि। तदनन्तरं स्यन्दुप्रस्रवणे इति धातुः अधुना पठ्यमानः वर्तते। तत्र स्यन्दते स्यन्दते स्यन्दे, सस्यन्दिषे सस्यन्त्से, सस्यन्दिद्ध्वे सस्यन्ध्वे, स्यन्दिता स्यन्ता, एवं खलु इत्यादीनि रूपाणि उक्तानि। तत्र मूले कश्चन सिद्धान्तः अपि पठितः। वृद्ध्यस्य सनोः इति परस्मैपदे कृते ऊदित् लक्षणम् अन्तरङ्गमपि विकल्पं बाधित्वा चतुर्ग्रहणसामर्थ्यात् न वृद्ध्यस्य सनोः इति निषेधः भवत्येव इति। अतः सन्त्स्यति सन्दिश्यते सन्त्स्यते इति लृटि रूपाणि तत्र उक्तानि। लृटः अनन्तरं तत्र अस्माभिः लोटः अपि रूपाणि उक्तानि इति चिन्तयामि, इति स्मरामि। यद्यपि मूले तावत् तत्र स्यन्दिशिष्ट स्यन्त्सीष्ट इति आशीलिङ्गः रूपाणि प्रदत्तानि वर्तन्ते। अस्तु, वयं लृटः अनन्तरं पुनः एकवारं रूपाणि वदिष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। आत्मनेपदपक्षे तु ऊदित्वात् इड्विकल्पं मत्वा आह स्यन्दिष्यते स्यन्त्स्यते इति। इडभावे दस्य चर्त्वम्, आशीर्लिङ्गि सीयुटि ऊदित्वात् इड्विकल्पं मत्वा आह
स्यन्दिशिष्ट स्यन्सीष्ट इति। सम्यक्। तर्हि प्रकृतेः मूले इतः पूर्वं लृटः रूपं प्रदत्तं वर्तते। लृट् इत्येतस्य एवं खलु। लृटः अनन्तरं तत्र लोटि स्यन्दतां स्यन्देतां स्यन्दन्ताम् आम् एतानि उक्तानि स्मरामि लोटः रूपाणि उक्तानि, लङः अपि रूपाणि उक्तानि, लिङः अपि रूपाणि उक्तानि, आशीर्लिङः एव रूपाणि अस्माभिः अधुना अग्रे आरप्स्यन्ते। समीचीनम्। एतावान् भागः अस्माभिः गते पाठे पठितः। अधुना तावत् आम् एषः गतपाठः 1800-तमः पाठः आसीत्। अधुना तावत् अस्माकं क्रमे तत्र 19-तमः पाठः आरब्धो भवति, अथवा 19-तमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र उच्यते व्याख्यात्र उक्तमेव, नाम आशीलिङ्गि सीयुटि ऊदित्वाद् इडुविकल्पमत्वाः, नाम इटः पक्षे आदौ रूपाणि कथयन् अस्ति। सन्दिशिष्टा इति अस्ति खलु। तर्हि सन्दिशिष्ट सन्दिशीयास्तां सन्दिशीरन् स्यन्दिशिष्टाः स्यन्दिशीयास्तां स्यन्दिशीध्वं स्यन्दिशीय स्यन्दिशिवहि स्यन्दिशीमहि। सम्यक्। तदभावपक्षे नाम इडभावपक्षे स्यन्सीष्ट इति एवं खलु। स्यन्सीष्ट स्यन्सीयाताम् एवं खलु। स्यन्सीरन् स्यन्सीष्ठाः स्यन्सीयास्तां स्यन्सीध्वं स्यन्सीय स्यन्सीवहि स्यन्सीमहि एवं रूपाणि इडभावपक्षे अत्र ज्ञेयानि। ऊदित् खलु अयं धातुः, अतः कथयति व्याख्याता न वृद्भ्यश्चतुर्भ्यः इति निषेधस्तु न तयोः तयोः तङानयोरभावः अभावे एव तत्प्रवृत्तेरिति भावः। अस्तु, क्षन्तव्यः इति निषेधस्तु न तयोः इति नास्ति, क्षन्तव्यः तङानयोः इत्येव वर्तते। तङानयोः अभावे एव तत्प्रवृत्तेरिति भावः। नाम आत्मनेपदविषयः सः न भवति, परस्मैपदविषयः सः भवति इति भावः। अग्रे कथयति लुङिविशेषमाः द्विद्भ्यो लुङि इत्यादिना मूले कथयति द्विद्भ्यो लुङि इति परस्मैपदपक्षे अङ् इति कथयति द्वितादिलक्षण इति शेषः, नाम पुषाद्विताद् लुजः परस्मैपदेषु इत्यनेन इति भावः। सम्यक्। नलोपः अनिदितां हलुपतहायाः इति इत्यनेन इति शेषः इति व्याख्याता स्मारयति। सम्यक्। अतः कथं रूपाणि अस्य दत् एवम् अस्य दत् अस्य दताम् अस्य दन् अस्य दः अस्य दतम् अस्य दता अस्य दम् अस्य दाव अस्य दाम। समीचीनम्। कथयति आत्मनेपदपक्षे तु अङाभावात् ऊदिल्लक्षणम् इडविकल्पं मत्वा आह अस्यन्दिष्टा अस्यन्ता इति एवं खलु। अङ् अत्र न भवति, अतः अस्यन्दिष्टा अस्यन्दिषाताम् अस्यन्दिषत अस्यन्दिष्ठाः अस्यन्दिषाताम् अस्यन्दिष्ठ्वम् अस्यन्दिढ्ढ्वम् अस्यन्दिषि अस्यन्दिष्वहि अस्यन्दिष्महि। समीचीनं। तदनन्तरम् अस्यन्त इत्यस्ति खलु। तदेव नाम अङभावना अङ् यस्मिन् पक्षे न भवति तत्र इडागमविकल्पः। इडागमपक्षे अस्यन्दिष्ट, तदभावपक्षे अस्यन्त इति तदेव कथयति। तत्र इडभावपक्षे अस्यन्त स त इति स्थिते झलो झलि इति सलोपे दस्य चर्तुं खरिचैत्यनेन दकारस्य चर्तुं भवति, एवं खलु। अस्यन्त इति प्रथमपुरुषस्य एकवचने लुङि एव कथयति। न चापि इत्वेन ङित्वात् अन्यतां नलोपशङ्क्यः, नाम तेन नलोपः न भवति। कुतः? सिज् लोपस्य असिद्धत्वेन अनुपधत्वात् इति भावः।
एवं खलु सिज्लोपस्य असिद्धत्वेन अनुपधात्वात् इति भावः। उपधात्वं तत्र न लभ्यते एवं खलु तदेव अनिदिताम् इत्यस्य सूत्रार्थः पूर्णतया बुद्धौ यदि अस्ति तदा स्पष्टीभवति। उपधायाः इति खलु तत्र उच्यते। अनिताम् अङ्गानां हलन्तानाम् उपधायाः नकारस्य लोपः भवति। उपधां नकारः अत्र न लभ्यते। उपधाभूतः नकारः इति भावः। कुतः न लभ्यते इति चेत् सिज्लोपस्य असिद्धत्वेन सिज्लोपः अत्र सिद्धः नास्ति। अनुपधात्वात् न तत्र उपधाभूतः नकारः न लभ्यते इति भावः। नाम तस्य सूत्रस्य अत्र प्रवृत्तिर्न भवति निमित्ताभावे इति कथयति। अस्यन्त्साताम् अस्यन्त्सत इति लुङि एव अङ्गभावपक्षे इडभावपक्षे च द्विवचनस्य बहुवचनस्य च रूपद्वयम्। ततः व्याख्याता एव कथयन्नस्ति अग्रे अस्यन्थाः अस्यन्त्साथाम् अस्यन्ध्वम् उत्तमपुरुषे अस्यन्त्सि अस्यन्त्स्वहि अस्यन्त्स्महि इति लुङः रूपाणि एवं खलु। अग्रे तत्र मूले रूपत्रयं प्रदत्तं वर्तते खलु। अस्यन्त्स्यत् अस्यन्दिष्यत अस्यन्त्स्यत तत्र परस्मैपदविकल्पः भवति खलु। केन वृद्ध्यस्य सनो वृतादिभ्यः परस्मैपदं वा स्यात् परस्मैपदे सनि वा स्यात् स्ये सनि च स्य अत्र परतः वर्तते। अतः मूले अस्यन्त्स्यत् इति परस्मैपदपक्षे रूपं प्रदत्तं वर्तते। तर्हि अन्यानि कथं रूपाणि भविष्यन्ति? अस्यन्त्स्यत् अस्यन्त्स्यताम् अस्यन्त्स्यन् अस्यन्त्स्यः अस्यन्त्स्यत्थाम् अनेव तथा तस्थस्थमिपान्तान्तन्तामः तां तं तामः तस्थस्थमिपान् तां तम् आं तं मध्यमपुरुषद्विवचने अस्यन्स्तं बहुवचने अस्यन्स्यता उत्तमपुरुषे अस्यन्स्यतं नैव अस्यन्स्यम् अस्यन्स्याव अस्यन्स्याम एवम् अतीव यत्नेन अत्र रूपाणि इमानि वक्तव्यानि भवन्ति। अस्तु ततः आत्मनेपदपक्षे इडविकल्पः यतोहि ऊदित् वर्तते अयं धातुः मानव। अतः तत्र रूपद्वयं द्विविधानि रूपाणि भविष्यन्ति। अस्यन्त्स्यत इति इडभावपक्षे अस्यन्दिष्यत इति इडपक्षे। मूले तावत् इट्पक्षे रूपम् एकम् आदौ दत्तं वर्तते। किम् अस्यन्दिष्यत कथं रूपाणि अस्यन्दिष्यत अस्यन्दिष्येताम् अस्यन्दिष्यन्त अस्यन्दिष्यथाः अस्यन्दिष्येथाम् अस्यन्दिष्यत्वम् अस्यन्दिष्ये अस्यन्दिष्यावहे अस्यन्दिष्यामहे एवं रूपाणि सम्यक्। तदनन्तरं तदेव इडभावपक्षे आत्मनेपदे अस्यन्त्स्यत अस्यन्त्स्येताम् अस्यन्त्स्यन्त अस्यन्त्स्यथाः अस्यन्त्स्येथाम् अस्यन्त्स्यध्वम् अस्यन्त्स्ये अस्यन्त्स्यावहि अस्यन्त्स्यामहि एवं खलु। एवं रूपाणि अत्र एतद्धातुसम्बद्धमेव षत्वप्रकरणस्थम् अपि एकं सूत्रम् उच्यमानं वर्तते। तत् सूत्रं पठामः। अनुविपर्यनिभ्यस्यन्दतेरप्राणिषु इत्यस्ति। तत्र
अनुविपर्यभिनि अनुविपर्यभिनिभ्यः इति एकं पदं भवति पञ्चम्यन्तं, पञ्चमी विभक्तेः बहुवचनान्तं। ततः स्यन्दतेः इति षष्ठ्यन्तं, षष्ठीविभक्तेः बहुवचनान्तम् इदं च भवति। अप्राणिषु इदं सप्तम्यन्तम् अस्ति। आहत्य त्रीणि पदानि अस्मिन् सूत्रे वर्तन्ते। सम्यक्। तत्र अनुश्च विश्च परिश्च अभिश्च निश्च अनुविपर्यभिनयः तेभ्यः अनुविपर्यभिनिभ्यः इतरेतरयोगद्वन्द्वसमासः अत्र भवति। एवं खलु? न प्राणिनः अप्राणिनः तेषु अप्राणिषु नैतत्पुरुषसमासः। व्याख्याता कथयति एभ्य इति नाम सूत्रार्थः कृतः खलु। तत्र वस्तुतः अनुवृत्तिः अपि आदौ चिन्तनीया खलु। व्याख्याता अग्रे वक्ष्यति। आदौ तर्हि सूत्रार्थं पश्यामः। एभ्यः इति मूले उक्तं खलु। एभ्यः परस्य नाम एते ये परिगणिताः अत्र के के परिगणिताः? अनु वि परि अधि नि पञ्च उपसर्गाः परिगणिताः। एभ्यः परस्य प्राणिकर्तृकस्य स्यन्दतेः अप्राणिकर्तृकस्य स्यन्दतेः नाम यस्य कर्ता प्राणी न भवेत् तादृशस्यन्दधातोः एवं खलु। सस्य शोवास्यात् नाम सकारस्य षकारादेशः षत्वं विकल्पेन भवति इति भावः कथयति। सस्य इति कथमयमर्थः लभ्यते इति चेत् सहे साडस्सः इत्यतः सः इति षष्ठ्यन्तस्य अनुवृत्तेरिति भावः। ततः अनुवर्तितं भवति इति भावः। सम्यक् कथयति। शोवास्यादिति अपदान्तस्य मूर्धन्यः इत्यधिकारादिति भावः। मूर्धन्यादेशः भवतु इति उच्यते खलु। अतः तेन अयमर्थः लभ्यते। षकारः मूर्धन्यः खलु। एवं खलु। तर्हि तत्र उदाह्रियते मूले पश्यन्तु। अनुष्यन्दते अनुस्यन्दते वा जलं जलं प्राणित्वं न भजते खलु। मानवः अतः षत्वं भवति। अनुष्यन्दते विकल्पेन भवति। अनुस्यन्दते इति वक्तुं शक्नुमः। स्रावविशेषं प्राप्नोति इति भावः। अप्राणिषु किम् अनुस्यन्दते हस्ती प्रत्युदाहरणं स्पष्टमेव अस्ति खलु। मानवः हस्ती नाम गाजाः यः वर्तते सः अनुस्यन्दते। तस्य अनुस्यन्दनं तु कथम् इति द्रष्टव्यम्। मानवः इति अस्ति। तत्र अग्रे कश्चन विचारः व्याख्याता कथयति। ननु मत्स्योदके अनुष्यन्देते मत्स्योपि वर्तते उदकमपि वर्तते। उदकं नाम जलम्। अनुष्यन्देते इत्यत्र कथं षत्वं? कश्चन प्रयोगः एषः। क्वत्यः इति न उक्तवान् व्याख्याता, न च मूले उच्यमानम् अस्ति। कश्चन कवेः प्रयोगः स्यात् वा द्रष्टव्यम्। इति कथं षत्वं कथयति नाम कुतः एषा शङ्का क्रियते इति चेत् प्राणिकर्तृकत्वस्यापि सत्त्वात् तत्र मत्स्यः प्राणिरूपः अस्ति एव खलु इत्यतः अप्राणिष्विति परिदासात् इति मूले कथयन्तु। पश्यन्तु। अप्राणिषु इति परिदासात् मत्स्योदके अनुस्यन्देते इत्यत्रापि पक्षे षत्वं भवत्येव। प्राणिषु न इत्युक्तौ तु न स्यात्।
पर्युदासात् कथयति प्राणिकर्तृकस्य नेति न प्रतिषेधः, नाम इति प्रतिषेधः न, येन अत्र प्राणिकर्तृकस्यापि सत्त्वात् षत्वं न स्यात्, किन्तु प्राणिभिन्नकर्तृकस्य पर्युदासः आश्रीयते। एवञ्च प्राणि अप्राणिकर्तृकस्यापि अप्राणिकर्तृकत्व अनपायादिह षत्वनिर्बाधमिति भावः। तदेव तत्सदृशः तद्भिन्नः इत्युच्यते खलु। प्राणिसदृशः प्राणिभिन्नः अत्र विवक्षितः। एवं खलु। तदेव अत्र तत्सदृशः तद्भिन्नः, तत्सदृशस्य तद्भिन्नस्यापि ग्रहणं भवति। एवं खलु। यतोहि नयर्थौ द्वौ समाख्यातौ इति खलु उच्यते। पर्युदासप्रसज्यकौ, पर्युदासः सदृग्राहे प्रसज्यस्तु निषेधकृत् इति अनचिच इति सूत्रपठनवेलायाम् उक्तमासीत् इति भवन्तः स्मरेयुः। तर्हि तत्सदृशस्यापि ग्रहणं भविष्यति, तद्भिन्नस्यापि ग्रहणं भविष्यति। तर्हि प्राणिसदृशः मत्स्यः एव अस्ति, प्राणिभिन्नं जलं वर्तते, उभयोः अपि ग्रहणं भवति। अतः प्रकृते तदेव उक्तम्, अप्राणिषु इति पर्युदासात् मत्स्योदके अनुसन्ध्यते इत्यत्रापि पक्षेषत्वं भवत्येव। नाम अत्र एकः प्राणी अस्ति, अपरः अप्राणी अस्ति इति कृत्वा षत्वविकल्पः भवत्येव, पक्षषत्वमपि भवत्येव। यतोहि पर्युदासप्रतिषेधः अप्राणिषु इति अस्ति, परन्तु प्राणिषु न इति साक्षात् उच्यते यदि, तर्हि तु अत्र षत्वं न भविष्यति। यतोहि प्राणी अपि अत्र अस्ति मत्स्यः इति भावः। अतः प्रसज्य प्रतिषेधं पुरस्कृत्य अयम् अर्थः अत्र उपलब्धो भवति इति भावः। समीचीनम्। आम्, अग्रे गच्छामः। इदानीं तदेव एते वृदादयः ये पञ्च वर्तन्ते, तेषु अन्तिमः एषः धातुः कृपुसामर्थ्ये इति। 62-सप्तशततमः धातुः भवति। कृपुसामर्थ्ये व्याख्याता कथयति सामर्थ्यकार्यक्षमीभवनं। सामर्थ्य इत्यत्र अनुस्वारः योजनीयः। सामर्थ्यं कार्यक्षमीभवनं, नाम कार्ये क्षमता सामर्थ्यम् इति उच्यते। ऊदित्वाद् वेट्कोऽयं, नाम अयमपि धातुः तत्र वेट्कः वर्तते। एवं खलु। ऋदुपदः, नाम ऊकारसहितसंज्ञा भवति, कृप् इत्येवं धातुः अवशिष्यते, तत्र च उपधः ऋवर्णः भवति। कथयति तङि प्रथमपुरुषैकवचनस्य टेरेत्वे शपि लघुपदगुणे रपरत्वे कर्पते इति स्थिते सूत्रमारभ्यते। कर्पते इति इति प्रयोगः नापेक्षितः, परन्तु कर्पते इत्यत्र अन्यदपि कार्यं, कल्पते इति प्रयोगः अपेक्षितः, परन्तु कर्पते इति लब्धे सति अत्र अन्यत् कार्यं किञ्चन वक्तव्यं वर्तते। कृपोरोलः इति अस्ति सूत्रं। तत्र कृपः इति षष्ठ्यन्तं पदं भवति। उः नैव, कृपः इति षष्ठ्यन्तं पदं। ततश्च रा इति लुप्तषष्ठीकं पदं। व्याख्याता कथयति कृप इति लुप्तविभक्तिकं। कृप, आमामां, सम्यक् सम्यक् सम्यक्, क्षन्तव्यः। कृपा, कृपो इति श्रूयते खलु, तत्र कृपा इति एकं पदं भवति। कृपः इति प्रथमं पदं नास्ति, अत्र कृपा इति प्रथमं पदं वर्तते। तत् लुप्तषष्ठीकं वर्तते, तत्र षष्ठी लुप्ता वर्तते। अग्रे कथयति व्याख्याता षष्ठ्येकवचने उः इति ऋकारस्य रूपं। कृप अनन्तरं द्वितीयं पदं वर्तते उः, तयोः गुणेन कृपो एवं रीत्या श्रूयमाणं वर्तते इति भावः। कृपः इति पृथक् पदं लुप्तषष्ठीकम्, उः इति ऋ इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति। उरण् रपरः इत्यादौ यथा। अवयवषष्ठी
अवयवषष्ठी अत्र वर्तते क्व उः इत्यत्र। कृपः इत्यत्रापि प्रायः अवयवषष्ठी एव कथयति। कृपः उरिति स्थिते आदगुणे कृपोरिति भवति एवं तदुक्तमेव। अग्रे द्वितीयं पदं परिचाये तृतीयं पदं परिचाये इति व्याख्याता रः कथयति। रः इति षष्ठ्यन्तं, तद् षष्ठ्यन्तम् अस्ति। कथयति कृपोर्रः इति स्थिते रोरि इति रेफलोपे कृपोर इति भवति इति भावः। एवं खलु? नाम सन्धिकार्यं कथयन् अस्ति। पदे पदानां सम्यक्तया बोधं कारयन् अस्ति। लः इति प्रथमान्तम् अकारः उच्चारणार्थः। एवं खलु? विधेयः लकारः अस्ति अत्र व्यञ्जनरूपः। तदाह कृप उहुरः ल इति छेद इति। मूले पश्यन्तु। कृपः उहुरः लः इति छेदः, नाम सूत्रस्य एवं पदच्छेदः वर्तते। कथयति एतच्च ऋलुकसूत्रभाष्ये स्थितं, तत्र अयं छेदः उक्तः वर्तते। एवं खलु? कथयति कृप इत्यत्र का विभक्तिर्लुप्ता इत्यतः कृप इति लुप्तषष्ठीकमिति व्याख्यात्र पूर्वमपि उक्तं, मूले उच्यमानं कथयन् अस्ति। कृप इति लुप्तषष्ठीकं कथयति पकारात् अकारः उच्चारणार्थः इति कृप इत्यत्र। कथयति कृप् धातोः इति लभ्यते। नाम कृप इति धातुः यः वर्तते, नाम अयं प्रकृते कृपु इति धातोः कृप् इति यदवशिष्टं वर्तते तस्य इति अर्थः लब्धो भवति। तच्चा वर्तते, मूले उक्तं खलु तच्चा वर्तते, नाम कृपः रः लः इति पदत्रयम् आवर्तते इत्यर्थः। यथा अर्थवतधातुरप्रत्ययः प्रातिपदिकम् इत्यत्र अप्रत्ययः इति आवर्तते खलु, तद्वत् प्रकृतेपि आवर्तनं भवति। तथा च वाक्यद्वयं सम्पद्यते। कृपः रः लः इत्येकं वाक्यं मूले उक्तं खलु। तदाह व्याख्याता कथने अस्ति। तदाह कृपोर्यो रेफः तस्य लः स्यात् इति मूले पश्यन्तु। कृपः यः रेफः, नाम ऋवर्णे रेफः लब्धः वर्तते खलु गुणं कृत्वा कर्पते इत्यत्र। यः रेफः तस्य लः, नाम तस्य स्थाने लकारादेशः भवति। कथयति तथा च कल्पते इति भवति। व्याख्याता कथयन् अस्ति कल्पते इति भवति। एवं खलु? कथयति अग्रे व्याख्याता, नाम द्वितीयं वाक्यम् अग्रे कथयिष्यति, ततः पूर्वं कांश्चन विषयान् कथयन् अस्ति। कथयति कृपः उहु रः लः इति द्वितीयं वाक्यम्। एवं खलु? आवर्तनं भवति इत्युक्तं खलु। कथयति तत्र कृपः इति अवयवषष्ठ्यन्तम् उः इत्यत्र अन्वेति। एवं खलु? उः इति अवयवषष्ठ्यन्तं रेफे अन्वेति। तथा च कृपधातोः अवयवः यः ऋकारः तस्य यः रेफः, कृपधातोः यः अवयवः ऋवर्णः तस्य यः रेफः तस्य लकारः स्यादिति लभ्यते। ऋवर्णे रेफांशः भवति खलु, ऋ इति स्वरे। कथयति तत्र ऋकारावयवत्वं रेफस्य न सम्भवति इति रेफशब्दः रेफसदृशे ऋकारांशे लाक्षणिकः। रेफः न भवति, यतोहि सः तु पृथक्तया स्वरः, पृथक्तया एकः ह्रस्वमात्राकालिकः स्वरः खलु। तत्र रेफः व्यञ्जनं कथं तथा न भवति, परन्तु रेफसदृशे ऋकारांशे लाक्षणिकः इति, नाम तद्वत् तत्र कश्चन अंशः श्रूयते, सः विवक्षितः इति भावः। कथयति ल इत्यपि लकारसदृशे लुकारांशे लाक्षणिकः इति। तदाह कृपेर्ऋकारस्य अवयवः, मूले पश्यन्तु, कृपेः ऋकारस्य अवयवः यः रेफसदृशः तस्य च लकारसदृशः स्यात् इति। तर्हि वाक्यद्वयम् उक्तं खलु, एकं किं कृपो यः रेफः तस्य लः स्यात्, सम्यक्
अग्रे किमुक्तं कृपेः ऋकारस्य अवयवः यः रेफसदृशः तस्य लकारसदृशः स्यात् इति भावः। एवं खलु। किमर्थम् एवं वाक्यद्वयस्य अपेक्षा? तस्य स्पष्टता लिडादौ लिटि भवेत् कदाचित्, पश्यामः। एवं खलु। तर्हि तत्र लटि कानि रूपाणि? कल्पते कल्पेते कल्पन्ते कल्पसे कल्पेते कल्पद्वे कल्पे कल्पावहे कल्पामहे इति सामर्थ्यार्थपरकः च अयं धातुः इत्यपि वयं जानीमः, पश्यन्तश्च स्मः। एवं खलु। आम्, कथयति एवञ्च लिटि चकृप् ए इति स्थिते। एवं खलु। कथम् एषा स्थितिः लब्धा? कृप् कृप् ए, कृ कृप् ए, क्र कृप् ए, उरुत्, करकृप् ए, हलादिशेषः च कृप् क कृप् ए, कुहोश्चुः च कृप् ए इति स्थिते कथयति कित्वादगुणाभावे असंयोगा लिट् इति गुणः भवति खलु। ऋकारस्य एकदेशस्य रेफसदृशस्य लकारसदृशे सति चक्लुपे, अत्र लेखनदोषः अस्ति इति अवधानं कुर्वन्तु। चक्लृपे इति नास्ति, लकारे ऋवर्णः नास्ति, परन्तु अयं स्वरः एव एकः वर्तते। चक्लुपे, एवं खलु। चक्लुपे इति रूपं, नाम ऋलुक् इत्यत्र यः लृ वर्णः वर्तते खलु, सः अत्र सम्पद्यते इति भावः। इति रूपं कथयति कृपः रहलः इति छेदम् अभ्युपगम्य कृपधातोः रेफस्य लकारः इति व्याख्याने तु चक्लुपे इति न सिद्ध्येत्, वा न? यतोहि स्वरः अस्ति एषः चक्लुपे इत्यत्र लृ इति यः अस्ति। एवं खलु। परन्तु तत्र लेखने दोषः अस्ति। लृ वर्णः यथा लेखनीयः तथा नास्ति। अस्य च चर्चा अस्माभिः पूर्वं संज्ञाप्रकरणे कृता वर्तते। अतः भवन्तः अवगच्छन्तः स्युः एतं विषयमिति अहं विश्वसिमि। कथयति तदर्थम् आवृत्तिराश्रिता इति अभिप्रेत्य आह कल्पते चक्लुपे इति। कल्पते कल्पते इत्यादि तु उक्तमेव, चक्लुपे इति। तर्हि चक्लुपे चक्लुपिषे चक्लुपे चक्लुपिषे चक्लुप्से एवम् उदितो वर्तते खलु। अतः वेट्कत्वम् अस्य वर्तते, वलादौ आर्धधातुके परतः। कथयति इत्यादि सेन्दिवत् नाम सेन्दिवत् नाम सेन्दिवत् एव अत्र सर्वाणि अपि रूपाणि भवन्ति इति भावः। तर्हि लिटि कथं? तदेव चक्लुपे द्विवचने चक्लुपाते चक्लुपिरे चक्लुपिषे चक्लुप्से इति द्वितीयं रूपम् उक्तं खलु। चक्लुपाथे चक्लुपिध्वे चक्लुपिध्वे चक्लुब्ध्वे मध्यमपुरुषबहुवचनेपि रूपद्वयं। चक्लुपे चक्लुपिवहे चक्लुप्वहे चक्लुपिमहे चक्लुप्महे एवं रूपाणि अत्र अवगन्तव्यानि। उदित्वा तत्र तत्र वलादौ आर्धधातुके इड्विकल्पः अपि द्रष्टव्यः। समीचीनं। ततः लटः रूपाणि अस्माभिः दृष्टानि, लिटः अपि रूपाणि दृष्टानि। अधुना तत्र लुटि विशेषः द्रष्टव्यः वर्तते। आम्, तत्र व्याख्याता अपि किम् उक्तवान् अग्रे? कल्पते चक्ल ऊदित्वात् इडविकल्पं मत्वा आह चक्लुपिषे चक्लुप्से इति। ओह्, व्याख्यात्र सर्वाणि लिटः रूपाणि उक्तानि वर्तन्ते। सेन्दिवदिति चक्लुपाथे चक्लुपिध्वे चक्लुब्धे चक्लुपे चक्लिपिवहे चक्लिप्वहे चक्लिपिमहे चक्लुप्महे। आम्, मयापि इत्थमेव उक्तानि आसन्। आम्, अस्तु। लुटिविशेषः अस्ति, तदर्थं सूत्रमुच्यते। लुटिचक्लुपः, क्लुपः, अत्रापि स्वरविशेषः एषः लृ इति। लुटि इति सप्तम्यन्तम् एकं पदं भवति लुट् इत्येतस्य।
च इति अव्ययपदं भवति। क्लुपः इति पञ्चम्यन्तं भवति क्लुप् इत्येतस्य। व्याख्याता कथयति चकारात् वृद्ध्यः स्यसनोः इत्यतः स्यसनोरित्यनुकृष्यते एवं खलु। शेषात् कर्तृपरस्मैपदम् इत्यतः परस्मैपदम् इति। वाक्यशः इत्यतः वा इति च तदाह। लुटि स्यसनोरित्यादिना सूत्रार्थः द्रष्टव्यः। लुटि स्यसनोः च क्लुपेः परस्मैपदं वा स्यात्, नाम विकल्पेन परस्मैपदत्वं भवति इति एकः विषयः। तर्हि स्या क्व क्व आगच्छति वयं जानीमः। लृटि आगच्छति, लृङि लृङ्लकारे च आगच्छति। लुटि स्यसनोश्च अपि च लुटः विषयः तु साक्षात्। अतः त्रीणि निमित्तानि अत्र लुट्लकारः, स्य इति, सन् इति च। सन् यत्र आगमिष्यति तत्र पश्यामः। अस्तु, तर्हि अत्र पुनः लुटि तास् आगच्छति खलु। तासि परतः कश्चन विशेषः उच्यमानः वर्तते। एतेन तु परस्मैपदविकल्पः उक्तः। इदानीम् अग्रे सूत्रं तासि च क्लुपः इति। प्रकृतसूत्रे तत्र तासि इति अस्ति खलु। तास् इत्यस्य सप्तमीविभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। क्लुपः इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। प्रकृते व्याख्याता कथयति चकारात् सकाराद्यार्धधातुकं गृह्यते। चकारात् सकाराद्यार्धधातुकं गृह्यते। तत्र कथयति सेसिचि कृत सूत्रमस्ति। सेसिचि कृतच्रतच्रत इत्यतः से इति आर्धधातुकस्य इत्यतः आर्धधातुकस्य इड् इति च अनुवर्तते। न वृद्धश्चतुर्भ्यः इत्यतः न इति च अनुवर्तते। अग्रे गमेरिट् परस्मैपदेषु इत्यतः परस्मैपदेषु इति च। परन्तु अत्र आरम्भे उक्तवान् खलु चकारात् सकाराद्यार्धधातुकं गृह्यते। एवं खलु, नाम तस्य ग्रहणमत्र कर्तव्यमिति भावः। तच्च सेसिचि इत्यतः से इति अनुवर्तते खलु, तस्य ग्रहणं भवति इति प्रायः। अत एव सकारादिः इति अर्थः सूत्रे लप्स्यते खलु। पश्यामः सूत्रार्थमादौ पश्यामः। क्लुपेः परस्य इत्यादिना मूले पश्यन्तु। क्लुपेः परस्य तासेः सकारादेः आर्धधातुकस्य च। सकारादि आर्धधातुकं क्व याति? तत्र लृटि लृङि च आगच्छति। सिचः अपि आर्धधातुकसंज्ञा अस्ति वा? वक्तुं शक्यते खलु। अस्तु, पश्यामः। लुङि अपि पश्यामः। तर्हि किमुक्तम्? आर्धधातुकस्य च इट् न स्यात् तङानयोरभावे इति। नाम परस्मैपदे परतः एव। परस्मैपदे परतः इडागमः न भविष्यति इति भावः। सम्यक्। कल्प्तासि इति उच्यते। कल्प्तासि कथयति लुटि च क्लुपः इति परस्मैपदपक्षे ऊदिल्लक्षणम् इडविकल्पं बाधित्वा तासि च क्लुपः इति गुणनिषेधे रपरत्वे लत्वे रूपम्। रपरत्वं भवति, लत्वं च कृपौ रोलः इत्यनेन। अतः कल्प्तासि कल्प्तास्था। परन्तु प्रथमपुरुषस्य अपि रूपाणि अत्र भवितुमर्हन्त्येव खलु। कल्प्ता कल्प्तारौ कल्प्तारः कल्प्तासि कल्प्तास्थः कल्प्तास्थः कल्प्तास्मि कल्प्तास्वः कल्प्तास्मः। एवं खलु रूपाणि। अग्रे मूले अपरं रूपं किं दत्तं? कल्पितासे कल्प्तासे।
व्याख्याता कथयति परस्मैपदाभावे तु ऊदिल्लक्षणम् इडविकल्पं मत्वा आह कल्पितास्य नाम परस्मै नाम आत्मनेपदपक्षे इटः पक्षे इमानि रूपाणि कानि कल्पिता कल्पितारो कल्पितारः कल्पितासे कल्पितासाथे कल्पिताध्वे कल्पिताहे कल्पितास्वहे कल्पितास्महे इडभावपक्षे रूपं वर्तते किं कल्प्तासे तर्हि तस्य कथं रूपाणि कल्प्ता कल्प्तारौ कल्पतारः कल्प्तासे कल्पतासाथे कल्पताध्वे कल्प्ताहे कल्पतास्वहे कल्पतास्महे समीचीनम् अग्रे लृटः रूपाणि उक्तानि सन्ति व्याख्याता कथयति लृटि तु लुटि च क्लुपः इति परस्मैपदपक्षे ऊदिल्लक्षणम् इडविकल्पं बाधित्वा तासि च क्लुपः इति इणनिषेधं मत्वा आह कल्प्स्यति इति एवं खलु अतः परस्मैपदे कल्प्स्यति कल्प्स्यतः कल्प्स्यन्ति कल्प्स्यसि कल्प्स्यथः कल्प्स्यथः कल्प्स्यामि कल्प्स्यावः कल्प्स्यामः एवं खलु कथयति परस्मैपदाभावे तु ऊदित्वाद् इडविकल्पं मत्वा आह कल्पिष्यते आत्मनेपदपक्षे इटः पक्षे आत्मनेपदे अपि इटः पक्षे कल्पिष्यते मूले प्रदत्तं खलु एकं रूपं कल्पिष्यते कल्पिष्यते कल्पिष्यन्ते कल्पिष्यसे कल्पिष्येथे कल्पिष्यध्वे कल्पिष्यावहे कल्पिष्यामहे समीचीनं तदनन्तरं तत्रैव इडभावपक्षे कल्प्स्यते इति रूपं दत्तमस्ति कल्प्स्यते कल्प्स्येते कल्प्स्यन्ते कल्प्स्यसे कल्प्स्येथे कल्प्स्यध्वे कल्प्स्यावहे कल्प्स्यामहे इति इमानि च रूपाणि तत्र भवन्ति समीचीनं ततः आम् तर्हि लृटि विशेषसम्पन्नः अधुना अग्रे लोट् वर्तते तस्य यद्यपि मूले तु अग्रे आशीलिङ्गः रूपं प्रदत्तं वर्तते व्याख्यात्र लोटः रूपं प्रदत्तं वर्तते कल्पतां कल्पेतां कल्पन्तां तदेव कृपोर्वलः स्मर्तव्यं कल्पतां कल्पेतां कल्पन्तां कल्पस्व कल्पेतां कल्पध्वं कल्पयि कल्पावहै कल्पामहै लङः रूपं व्याख्यात्र अग्रे उक्तम् अकल्पता अकल्पता अकल्पेताम् अकल्पन्ता अकल्पथाः अकल्पेताम् अकल्पध्वम् अकल्पे अकल्पावहि अकल्पामहि सम्यक् ततः लिङ्गः रूपम् अग्रे प्रदत्तं वर्तते कल्पेत कल्पेयातां कल्पेरन् कल्पेथाः कल्पेयाथां कल्पेध्वं कल्पेय कल्पेवहि कल्पेमहि एवं खलु क्षन्तव्यः अग्रे कथयति व्याख्याता आशीलिङ्गे ऊदिल्लक्षणम् इड्विकल्पं मत्वा आह कल्पिशीष्ट नाम इट्पक्षे आदौ उच्यते कल्पिशीष्ट कल्पिशीयास्तां कल्पिशीरन् कल्पिशीष्ठाः कल्पिशीयास्तां कल्पिशीध्वं कल्पिशीय कल्पिशीवहि कल्पिशीमहि सम्यक् कथयति क्लुप्सीष्ट इति एवं खलु क्लुप्सीष्ट नाम तत्र इडागमः यस्मिन् पक्षे न भवति तस्मिन् पक्षे इति भावः क्लुप्सीष्ट क्लुप्सियातां क्लुप्सियास्तां क्लिप्सीरन् क्लिप्सीष्ठाः क्लिप्सियास्तां क्लिप्सीध्वं क्लुप्सीय क्लुप्सीवहि क्लिप्सीमहि एवं खलु व्याख्याता कथयति इडभावे लिङ्सिजावात्मनेपदेषु दित्वान्न गुणः अस्तु अग्रे लुङि लुङ् भवति खलु अग्रे तस्य रूपं व्याख्याता कथयति अक्लुपत् द्विभ्यो लुङि इति परस्मैपदपक्षे द्वितादिलक्षणे अङि सति ङित्वान्न गुणः एवं खलु अतः किमुक्तवान् अक्लुपत् गुणः न भवति कथयति अनभावे तु ऊदिलक्षणम् इडविकल्पं मत्वा आह अकल्पिष्ट नाम तत् अत्र आत्मनेपदे तर्हि परस्मैपदे कथं रूपाणि अक्लुपत् अक्लुपताम् अक्लुपन् अक्लुपः अक्लुपतम् अक्लुपत अक्लुपम् अक्लुपाव अक्लुपाम सम्यक्
ततः अग्रे व्याख्याता अङभावे ऊदिल्लक्षणम् इडविकल्पमत्वा आह अकल्पिष्ट नाम इटः पक्षे अकल्पिष्ट अकल्पिषाताम् अकल्पिषत अकल्पिष्ठाः अकल्पिषाथाम् अकल्पिड्भम् अकल्पिषि अकल्पिष्वहि अकल्पिष्महि इडभावपक्षे अक्लुप्ता अक्लुप्त अक्लुप्साताम् अक्लुप्सत सिच् भवति खलु तदनन्तरं मध्यमपुरुषे अक्लुप्ताः अक्लुप्साथाम् अक्लुप्ध्वम् उत्तमपुरुषे अक्लुपे एवं खलु अक्लुपावहि अक्लुपामहि एवं खलु नाम इडभावपक्षे तत्र एकमेव रूपं दत्तमस्ति खलु मूले अक्लुप्ता मया अन्यानि रूपाणि सम्यक् उक्तानि वा अक्लुप्त अक्लुप्सातां नाम इड् न भवति तावदेव सिच् तु तिष्ठति अक्लुप्सत अक्लुप्ताः अक्लुप्साथाम् अक्लुप्ध्वम् अक्लुपे इति वा अक्लुपावहि अक्लुपामहि एवं खलु इति चिन्तयामि अस्तु क्वचित् प्रक्रियादोषः स्यात् चेत् परिष्करणीयः भवद्भिः अग्रे कथयति व्याख्याता अकल्प्स्यत इति अकल्प्स्यदिति कथयति लुङि लुटिचक्लुपः इति प्रश्नपदपक्षे ऊदिल्लक्षणम् इडविकल्पं बाधित्वा तासिचक्लुपः इति निषेधः इति भावः एवं खलु नाम आत्मनेपदपक्षे अकल्पिष्यत अकल्पिष्येताम् अकल्पिष्यन्त अकल्पिष्यथाः अकल्पिष्यथाः अकल्पिष्येताम् अकल्पिष्यध्वम् अकल्पिष्ये अकल्पिष्यावहि अकल्पिष्यामहि एवं खलु ततः परस्मैपदाभावपक्षे परस्मैपदाभावपक्षे तु ऊदिल्लक्षणम् इडविकल्पं मत्वा आह नैव प्राक्तनपङ्क्ति या वर्तते खलु लृङीस्ये लुटिविकल्पः तत्र अकल्प्स्यत इति एकं रूपम् उक्तवान् खलु अकल्प्स्यत् इति अकल्प्स्यत् परन्तु पुनः व्याख्याता कथयति अकल्पिष्यत अकल्प्स्यत तर्हि अकल्प्स्यत् इति रूपं मूले न दृश्यते खलु मूले तु रूपद्वयमेव दृश्यते अकल्पिष्यत अकल्प्स्यत तर्हि मूले एकं रूपं अपगतं वर्तते वा इति अकल्प्स्यत् इति व्याख्याता यं रूपं यद्रूपं कथयन् अस्ति अतः तत्र योजनीयम् अकल्प्स्यत् खलु तद् योजनीयमिति भाति अकल्प्स्यत् अकल्प्स्यताम् अकल्प्स्यन् अकल्प्स्यः अकल्प्स्यतम् अकल्प्स्यत अकल्प्स्यम् अकल्प्स्याव अकल्प्स्याम इति व्याख्याता कथयन्नस्ति मूले तद्रूपं नोक्तम् अस्ति अतः एतां पङ्क्तिं पुनः पश्यन्तु लुङिस्ये लुटिचक्लुपः इति परस्मैपदपक्षे ऊदिल्लक्षणम् इडविकल्पं मत्वा आह इडविकल्पं बाधित्वा तासिचक्लुपः इति इणनिषेध इति भावः एवं खलु एतद्रूपं मूले न दृश्यते मम पुस्तके भवतां पुस्तके स्यात् कदाचित् अस्तु अग्रे गच्छति परस्मैपदाभावपक्षे तु ऊदिल्लक्षणम् इडविकल्पं मत्वा आह अकल्पिष्यत अत्र रूपाणि भविष्यन्ति अकल्पिष्यत अकल्पिष्येताम् अकल्पिष्यन्त अकल्पिष्यथाः अकल्पिष्येताम् अकल्पिष्यध्वम् अकल्पिष्ये अकल्पिष्यावहि अकल्पिष्यामहि अकल्प्स्यत इति मूले पश्यन्तु अकल्प्स्यत इडभावपक्षे आत्मनेपदे इति भावः अकल्प्स्यत अकल्प्स्यताम् अकल्प्स्यन्त अकल्प्स्यथाः अकल्प्स्यथाम् अकल्प्स्येथाम् अकल्प्स्यध्वम् अकल्प्स्ये अकल्प्स्यावहि अकल्प्स्यामहि एवं खलु तत्र लुङः
रूपेषु मया कश्चन दोषः आचर्यते इति मम भाति। नाम अक्लुप्त नाम आत्मनेपदपक्षे इति सति आत्मनेपदपक्षे इडभावे च तत्र पुनः एकवारं सम्यक्तया वक्तुं यते अक्लुप्त इति दत्तमस्ति खलु अक्लुप्त अक्लुप्साताम् अक्लुप्सता अक्लुप्ताः अक्लुप्साताम् अक्लुब्ध्वम् अक्लुप्सि अक्लुप्स्वहि अक्लुप्स्महि यतोहि सिच् तु उत्तमपुरुषे अपि भविष्यति खलु अतः एवं तत्र कृपया परिष्कुर्वन्तु। अस्तु अग्रे कथयति व्याख्याता मूलं प्रति इङ्गितं करोति वृदिति कथयति वृतेः समाप्त्यर्थकात् कर्तरि क्विप् तदाह वृत्त इति वृत्तः सम्पूर्णो द्युतादिर्वृतादिश्चेत्यर्थः वृत् इत्यस्य अत्र वृत् इति धातुः समाप्त्यर्थकात् नाम समाप्त्यर्थकः अपि भवति अतः क्विप् इति उक्तं नाम तत्र क्विप् इति प्रत्ययः उक्तः वर्तते इति भावः सम्पन्नम् इति भावः इति धातुविशेषः पृथक्तया नास्ति इति वृत् नाम इति सम्पन्नं कथयति व्याख्याता गत्यर्थः कर्मकश्लिषशींस्था सवसजनरुहजीरतिभ्यश्चिति एकं सूत्रमग्रे पठेष्ये इति कर्तरिक्तः वृत्तशब्दस्य विवरणं सम्पूर्ण इति द्युतादयः कृपूपर्यन्ताः अनुदात्तेतः गताः इति भावः एवं खलु तर्हि वृत् किमपि उक्त्वा समाप्तिः यदा कश्चन विषयः समाप्तः तर्हि अन्ते एवं वृत् इति कथयामः नाम इति सम्पन्नम् इति भावः यदि समाप्त्यर्थकत्वम् अस्य वृत् इत्यस्य अपि वर्तते तस्मात् क्विपि सति कर्तरि क्विपि सति तत्र वृत् इति प्रयोगः सिद्ध्यति इति अर्थः समीचीनम् अधुना अग्रे तत्र कथयति व्याख्याता अथ त्वरत्यन्ता इति मूले पश्यन्तु अथ त्वरत्यन्तास्त्रयोदश अनुदात्तेतः शितश्च एवं खलु तत्र एते नाम अनुदात्तेतः वर्तन्ते तर्हि इतः पूर्वमपि अस्माभिः अनुदात्तेतः एव पठितः खलु सत्यम् अतः कृपूपर्यन्ताः अनुदात्तेतः अधुना पुनः एते त्रयोदश अग्रे विशेषेण त्वरत्यन्तः नाम त्वर इति धात्वन्ताः अनुदात्तेतः वर्तन्ते शितश्च वर्तते नाम शितः अपि एते वर्तन्ते इति भावः नाम केचन अत्र अनुदात्तेतः वर्तन्ते केचन शितः अथवा सर्वेपि अनुदात्तेतः सन्तः शितोऽपि वर्तन्ते इति द्रष्टव्यं प्रथमः धातुः तु तथा न भासते घट इति वर्तते अग्रे धातुः व्याख्याता कथयति ङित्वरा सम्भ्रमे इत्यन्ताः इत्यर्थः अग्रे पठिष्यन्ते एते त्रयोदश भवन्ति अस्तु शितश्चेति नाम शितसंज्ञकाः इत्यर्थः शित्कार्यभाजः इति वा तर्हि धातुपाठे एव एतेषां शित्वम् उक्तं वर्तते वा इति भाति शितः न सन्ति चेदपि शित्वातिदेशः अत्र धातुपाठवचनसामर्थ्यादेव कृतः वर्तते वा इति भाति सद्यः अग्रे पश्यामः कथेन अस्ति खलु ङित्वा सम्भ्रमे इत्युक्त्वा घटादयः शितः इति वक्ष्यमाणत्वादिति भावः नाम घटादयः शितः भवन्ति इति अग्रे वक्ष्यते कथयति षित्फलं तु स्त्रियाम् इत्यधिकारे षिद्विधादिभ्यः इत्यं नाम षिद्विधादिभ्योम् इति तत्र षिद्भ्यः अङ् प्रत्ययः भवतु घटा व्यथा इत्यादीनि रूपाणि स्त्रियाम् अङन्तत्वात् टाबन्तानि सिद्ध्येयुः तदर्थं षित्करणम् इति एवं तर्हि षित्करणमत्र अतिदिश्यते इति अवगन्तव्यम् घटचेष्टायाम् इत्यस्ति खलु तर्हि
घटते इति लटिरूपाणि भवन्ति खलु, लटिरूपम् एकं प्रदत्तं वर्तते खलु, तर्हि कथं रूपाणि? घटते, घटेते, घटन्ते, घटते, घटेथे, घटद्धे, घटे घटावहे, घटामहे, अकर्मकः अयं धातुः भवति। आम्, लीटः अपि एकं रूपं प्रदत्तं वर्तते, जघटे। अतः विद्यमानानि सर्वाणि रूपाणि अत्र सकृत् वदामः। अग्रे अत्र सिद्धान्तपरा अपि काचित् विशिष्टा चर्चा करिष्यते। लिटः रूपं किं दत्तं? जघटे इति, एवं खलु? तर्हि जघटे, जघटाते, नाम तद् घट्घट ए, घघट ए, अभ्यासकार्ये जघट ए। तत्र जघटे, जघटाते, जघटिरे, जघटिषे, जघटाथे, जघटिद्धे, जघटे, जघटिवहे, जघटिमहे। सम्यक्। ततः लुट् घटिता, घटितारो, घटितारः, घटितासे, घटितासाथे, घटिताद्धे, घटिताहे, घटितास्वहे, घटितास्महे। ततः लृट् घटिष्यते, घटिष्येते, घटिष्यन्ते, घटिष्यसे, घटिष्येथे, घटिष्यद्ध्ये, घटिष्ये, घटिष्यावहे, घटिष्यामहे। ततः लोट् घटतां, घटेतां, घटन्तां, घटस्व, घटेतां, घटध्वं, घटै, घटावहै, घटामहै। ततः लङ् अघटत्, अघटये, अघटत्, अघटताम्, अघटन् नैव, अघटत्, अघटताम्, अघटन्त, एवं खलु? अघटथाः, अघटथाम्, अघटध्वं, न, अघटत्, अघटेताम्, एवं खलु? एत्वं भवति खलु? एत्वमिति न, परन्तु आ इत्यस्य तत्र इ इति आयाति खलु, ततः गुणः भवति तत्र, एवं किल? अस्तु, तत्र आम्, तर्हि अघटत, अघटेताम्, अघटन्त, अघटताः, अघटथाः, अघटेथाम्, अघटध्वम्, अघटे, अघटावहि, अघटामहि। ततः अग्रे लिङ्लकारः भवति। घटेत, घटेयातां, घटेरन्, घटेथाः, घटेयाथां, घटेध्वं, घटेय, घटेवहि, घटेमहि। आश्रिलिङ्ग् घटिशिष्ट, घटिशियास्तां, घटिशीरन्, घटिशिष्ठाः, घटिशियास्थां, घटिशीध्वं, घटिशीय, घटिशीवहि, घटिशीमहि। ततः लुङ् अघटिष्ट, अघटिषाताम्, अघटिषत, अघटिष्ठाः, अघटिषाथाम्, अघटिध्वम्, अघटिषि, अघटिष्वहि, अघटिष्महि। तदनन्तरं लृङ् लुङ् सम्पन्नः खलु, लृङ् अघटिष्यत, अघटिष्येताम्, अघटिष्यन्त, अघटिष्यथाः, अघटिष्येथाम्, अघटिष्यध्वम्, अघटिष्ये, अघटिष्यावहि, अघटिष्यामहि। समीचीनम्। अत्र केचन सैद्धान्तिकाः विचाराः, व्याख्याता कथयति तत्फलं द्विति मूले पश्यन्तु। घटादयो मितः इति वक्ष्यमाणेन मितसंज्ञा इति, मितसंज्ञा वक्ष्यते अग्रे, घटादयो मितः इत्यनेन मित्वातिदेशः घटादीनां वक्ष्यते। कथयति तत्फलं तु णौ मितां ह्रस्वः इति, एवं खलु? चिण्णमुलोर्दीर्घोऽन्यतरस्याम् इति अग्रे वक्ष्यते। कथयति व्याख्याता तत्फलं नाम मित्वफलं तु मितां ह्रस्वः इति, णौ ह्रस्व नाम णिचि परतः ह्रस्वविधानं भवति इति फलं भवति। चिण्णमुलोर्दीर्घोऽन्यतरस्याम् इति दीर्घश्च वक्ष्यते, दीर्घोऽपि अग्रे वक्ष्यते। अग्रे अस्ति अत्र सैद्धान्तिकः कश्चन विशिष्टः विचारः, तं विचारं पुरस्कृत्य वयम् अग्रे पठिष्यामः। अग्रिमे पाठे, अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिः हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च बुहादिप्रकरणस्यास्य अस्माकं क्रमे नवदशोत्तरशततमः पाठः अथवा एकोनविंशोत्तरशततमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।